नमस्कार मित्राणि, शुभसन्ध्या। तो विगतेषु समयेषु वयं महाकविकालिदासस्य कृति पुनश्च तस्य जीवनीसम्पर्के आलोचनां कृतवन्तः। सम्प्रति वयं महाकविभासस्य जीवनीसम्पर्के पुनश्च कृतिसम्पर्के तु आलोचनां कृतवन्तः। सम्प्रति कांश्चन प्रश्नान् अत्र आलोचनां कुर्मः एव। तस्य कृतीनां सम्पर्के, तस्य जीवनीसम्पर्के केचन महत्त्वपूर्णप्रश्नाः सन्ति। तान् प्रश्नानेव अत्र आलोचनां कुर्मः एव। तर्हि तावत्पर्यन्तम् अत्र ये खलु नूतनाः सन्ति ते सब्स्क्रैब् इत्यादिकं कर्तुं शक्नुवन्ति। नियुक्तिसम्पर्के सूचनाः प्राप्तुम् इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु। पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये अपि प्रविशन्तु एव। तर्हि आरम्भं कुर्मः। ततः पूर्वं महाकविभासस्य ये खलु कृतयः सन्ति तान् एकवारं पश्यन्तु एव। महाकविभासस्य एव प्रमुखतः त्रयोदशकृतयः सन्ति। एतत् स्मरणे अस्माकम् अस्ति एव। किं किं ते भवन्ति इत्युक्ते एकम् अस्ति एव अभिषेकनाटकम्, अन्यमेकं भवति प्रतिमानाटकं, पुनश्च महाभारतसन्दर्भात् भवति मध्यमव्यायोगः, दूतकाव्यं, कर्णभारः, दूतघटोत्कचः, पञ्चरात्रम्, उरुभङ्गः, बालचरितं, पुनश्च प्रतिज्ञयोगन्धनारायणः, पुनश्च स्वप्नवासवदत्तं यत् खलु प्रसिद्धं भवति तस्य कृतिषु अभिमारकं, दरिद्रचारुदत्तम्। एते त्रयोदशानि तस्य नाटकानि सन्ति एव। सम्प्रति प्रश्नोत्तरं प्रति गच्छामः एव। भासस्य लोककथा आधारितं नाटकम् अस्ति। यद्यपि भासस्य त्रयोदशनाटकानि सन्ति, तेषु त्रयोदशनाटकेषु लोककथा आधारितं नाटकं किं भवति इति प्रश्नं करोति अत्र। दूतवाक्यं, बालचरितम्, उरुभङ्गं, प्रतिज्ञयोगन्धनारायणम्। अत्र सम्यक् उत्तरं किं भवति भवन्तः वक्तुं तु शक्नुवन्ति। सम्यक् अस्ति एव। भासस्य लोककथा आधारितं नाटकम् एतेषु किं भवति? दूतवाक्यं, बालचरितम्, उरुभङ्गं, प्रतिज्ञयोगन्धनारायणम्। वदामः पश्यामः चेत् अत्र सम्यक् उत्तरं किं भवति? बालचरितम् इति। बालचरितमेव किं भवति? लोककथा आधारितमेव नाटकं भवति। यत्र खलु भवन्तः बालचरितविषये सामान्यरूपेण अवगच्छन्तु। एतत् किं भवति? पञ्च अङ्कात्मकं नाटकं भवति। अत्र पञ्च अङ्काः सन्ति, एतत् स्मरणे स्थापयन्तु। श्रीकृष्णस्य जन्मतः कंसवधपर्यन्तम् अत्र सम्पूर्णविषयवर्णनम् अस्ति एव। एतदपि स्मरणे स्थापयन्तु। बालचरितनाटके किं वर्णितम् अस्ति इत्युक्ते बालचरितनाटके श्रीकृष्णस्य जन्मतः आरभ्य कंसवधपर्यन्तम् अत्र वर्णितं भवति। बाल इत्युक्ते श्रीकृष्णस्य बाल्यकालस्य विषये अत्र वर्णनं भवति। एतत् स्मरणे स्थापयन्तु। एतत् किं भवति? लोककथा आधारितम् एकं नाटकम् अस्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। कस्मिन् नाटके भरतवाक्यस्य अभावः अस्ति? बालचरितं, दूतो घटोत्कचः, दूतवाक्यं, स्वप्नवासवदत्तं। वक्तुं शक्नुमः एव। अत्र सम्यक् उत्तरं किं भवति? कस्मिन् नाटके भरतवाक्यस्य अभावः अस्ति इति। बालचरितं, दूतो घटोत्कचः, दूतवाक्यम् अथवा स्वप्नवासवदत्तम्। अत्र सम्यक् उत्तरं किं भवति? भवन्तः अपि वक्तुं शक्नुवन्ति एव। भरतवाक्यस्य अभावः अस्ति। सम्यक् अत्र सम्यक् उत्तरं भवति दूतो घटोत्कच इति। अत्र किं भवति? भरतवाक्यस्य एव अभावः अस्ति। तद्वदेव अन्यमेकमपि भवति, तद्भवति चारुदत्तम् इति। चारुदत्ते किमस्ति? अत्र भरतवाक्यमेव नास्ति। दरिद्र नाम निर्धनः ब्राह्मणचारुदत्तः, पुनश्च वसन्तसेनायाः एका अस्ति, सा एका वेश्या भवति। एतयोः विषये प्रणयविषये अत्र वर्णनं भवति। अत्र भरतवाक्यमेव नास्ति। अतः एतदपि किं भवति? असम्पूर्णम् इति अपि बहूनां मतमपि भवति। एतत् स्मरणे स्थापयन्तु। चारुदत्तम् इति अत्र भरतवाक्यस्य अभावः अस्ति। एतत् पुनश्च किम् असम्पूर्ण इति अपि बहूनां मतं भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः किमस्ति पश्यन्तु। दूतो घटोत्कच नाटकस्य प्रधानपात्रम् अस्ति। एतत् नाटकस्य नाम भवन्तः जानन्ति, दूतो घटोत्कच इति। एतस्य नाटकस्य प्रधानपात्रं कः अस्ति? घटोत्कचः, भीमः, दुर्योधनः, श्रीकृष्णः। वदामः अत्र सम्यक् उत्तरं किं भवति? दूतो घटोत्कच नाटकस्य प्रधानपात्रं कः अस्ति? घटोत्कच, भीमः, दुर्योधनः, श्रीकृष्णः इति। सम्यक् उत्तरमेव भवति। दूतो घटोत्कच नाटकस्य प्रधानपात्रम् इति कश्चन भवति, स भवति एव घटोत्कच इति। घटोत्कचे भवति किं? घटोत्कचे भवति घटोत्कच नाटकस्य प्रधानपात्रम् इति। सामान्यरूपेण घटोत्कचनाटकविषये अपि जानीमः एव। अभिमन्युः यदा मृत्युः भवति तदा श्रीकृष्णः घटोत्कचं दूतरूपेण एव धृतराष्ट्रं निकष प्रेषयति। किन्तु तत्र किं भवति? दुर्योधनः तस्य उपेक्षां करोति। उपेक्षां कृत्वा तं प्रेषयति।
दूतो घटोत्कच इत्युक्ते घटोत्कच दूतरूपेण गच्छति। कस्य आदेशेन अथवा कस्य कस्मात् अनुमतिं नीत्वा इत्युक्ते श्रीकृष्णात् एव। श्रीकृष्णस्य आज्ञाम् अनुपाल्य एव अभिमन्युः मृत्युः परं सः किं करोति, घटोत्कच धृतराष्ट्रं निकष एव गच्छति दूतरूपेण, किन्तु तस्मिन् स्थाने दुर्योधनः किं करोति, तस्य उपेक्षां करोति एव। अनन्तरं परवर्तिदिवसे सः युद्धं कर्तुम् आगच्छति एव। अस्तु, परवर्ती अस्ति प्रश्नः अस्ति, पश्यामः। परवर्ती प्रश्नः अस्ति, दूतवाक्यम् अस्ति, क्षम्यतां, दूतवाक्यम् अस्ति, व्यायोगः एकाङ्की समवकारः डिमः। एकं प्रश्नमत्र आगच्छति, दूतवाक्यम् अस्ति, व्यायोगः एकाङ्की समवकारः डिमः। अत्र किं सम्यक् उत्तरं भवति, भवन्तः वक्तुम् अर्हन्ति एव। दूतवाक्यं भवति एकाङ्की। परवर्ती प्रश्नं पश्यामः। पञ्चमप्रश्नः किम् अस्ति, लिप्तम् इव तमो अगानि वर्षति वाञ्छनं नभः, असत्पुरुषेषु एव दृष्टि विफलतां गता। श्लोकः कस्य ग्रन्थे अस्ति इति प्रश्नं करोति। अयं श्लोकः कस्मिन् ग्रन्थे अस्ति अथवा कस्मिन् पुस्तके अस्ति, बालचरिते, पञ्चरात्रे अथवा मध्यमव्यायोगे। सम्यक् उत्तरमत्र किं भवति, भवन्तः अपि वक्तुम् अर्हन्ति एव। अयं श्लोकः कस्मिन् ग्रन्थे अस्ति अथवा पुस्तके, बालचरिते अथवा पञ्चरात्रे अथवा मध्यमव्यायोगे। सम्यक् उत्तरमत्र यदि पश्यामः चेत् अत्र सम्यक् उत्तरं भवति बालचरिते। एतत् श्लोकः बालचरिते इति एव नाटके एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। श्रीकृष्णः नायकः अस्ति, श्रीकृष्णः कस्मिन् नाटके नायकरूपेण अस्ति एव, अथवा क्षम्यतां, श्रीकृष्णः कीदृशः नायकः इति अत्र प्रश्नं करोति। अत्र नाटकानां विषये न पृच्छति, अत्र प्रश्नं करोति, श्रीकृष्णः कीदृशः नायकः अस्ति, धीरोदत्तः, धीरोदात्तः, धीरललितः, कोऽपि नास्ति। प्रश्नः अयं भवति, आगच्छति बालचरितात् एव। बालचरित्रे एव तत्र उल्लिखितः अस्ति श्रीकृष्णः कीदृशः नायकः इति। अतः वदामः श्रीकृष्णः कीदृशः नायकः अस्ति, धीरोदत्तः, धीरोदात्तः, धीरोललितः अथवा कोऽपि नास्ति। सम्यक् एव, धीरोदात्तः। अत्र श्रीकृष्णः धीरोदात्तः एव आसीत्, धीरः पुनश्च उदात्तः, धीरः उद्धतः न आसीत्। अतः ये खलु ए इति वदन्तः सन्ति, तेषाम् उत्तरं किमर्थम् अशुद्धम् इत्युक्ते श्रीकृष्णः धीरः पुनश्च उद्धतः एतादृशः न आसीत्, धीरः उदात्तः आसीत् एव, उदात्तपूर्णः आसीत्, धीरपुरुषः आसीत्, धैर्यवान् पुरुषः आसीत् एव। परवर्ती प्रश्नं पश्यन्तु। बालचरितस्य नायकः अस्ति, बालचरित इति भवन्तु नाटकं तु जानाति एव, बालचरित इति नाटकस्य नायकः कः भवति, भीमः, दुर्योधनः, श्रीकृष्णः, श्रीरामः। वदामः अत्र सम्यक् उत्तरं किं भवति, बालचरित इति नाटकस्य नायकः कः भवति, बालचरित इति नाटकस्य नायकः भवति, कस्य विषये वर्णनं भवति इत्युक्ते श्रीकृष्णस्य विषये, श्रीकृष्णस्य जन्मवृत्तान्तविषये अत्र सम्यक् रूपेण वर्णितम् अस्ति। अतः अत्र सम्यक् उत्तरं किं भवति, श्रीकृष्णः नायकः, नाम बालचरित इति नाटकस्य नायकः कः भवति इत्युक्ते श्रीकृष्णः एव अत्र किं भवति, बालचरितस्य एव नायकः अस्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। श्रीकृष्णस्य बाललीला आधारितः नाटकम् अस्ति, श्रीकृष्णस्य बाल्यलीलां कस्मिन् नाटके एव वर्णनं भवति, बालचरितं, मध्यमव्यायोगः, पञ्चरात्रं, प्रतिमानाटकं। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, बालचरितम् इति। बालचरित्रे एव श्रीकृष्णस्य बाल्यकालं वर्णितम् अस्ति, पूर्वमपि मया उक्तमेव। मध्यमव्यायोगे भीमस्य विषये, पञ्चरात्रि एव अत्र अधिकाधिकं दुर्योधनः पुनश्च तस्य गुरु द्रोणाचार्यविषये, प्रतिमानाटके एव प्रतिमानां विषये वर्णनं भवति एव। अतः सम्यक् विकल्पः अत्र किं भवति, बालचरिते इति। बालचरिते एव श्रीकृष्णस्य बाल्यलीलां सम्यक् रूपेण वर्णनं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। महाभारतकथाधारितं नाटकं नास्ति, अतः यानि नाम ये विकल्पाः सन्ति तेषु विकल्पेषु किं भवति, एकं नाटकम् अस्ति यः खलु महाभारतसन्दर्भात् एव नास्ति, उरुभङ्गः, पञ्चरात्रं, स्वप्नवासवदत्तं, मध्यमव्यायोगः। वदामः अत्र सम्यक् उत्तरं किं भवति, उरुभङ्गः, पञ्चरात्रं, स्वप्नवासवदत्तम् अथवा मध्यमव्यायोगः। सम्यक् अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, महाभारतकथाधारितं नाटकं नास्ति इत्युक्ते एतेषु उरुभङ्गः, दुर्योधनस्य उरुभङ्गविषये अत्र वर्णनं भवति, पञ्चरात्रमपि महाभारतसन्दर्भात् अस्ति, मध्यमव्यायोगो इत्युक्ते भीमस्य विषये वर्णनं भवति, किन्तु स्वप्नवासवदत्तम् अत्र किं न भवति, महाभारतकथासहितं सम्बन्धितं न भवति। अतः सम्यक् विकल्पः अत्र किं भवति, ऑप्शन सी एव, स्वप्नवासवदत्तम् इति।
परवर्ती प्रश्नम् अस्ति पश्यन्तु। पञ्चरात्रं रूपकस्य प्रधानरसः अस्ति। पञ्चरात्रम् इति यद् रूपकम् अथवा नाटकम् अस्ति तस्य रसः किम् अस्ति? वीररसः अथवा हास्यरसः अथवा शृङ्गाररसः अथवा रौद्ररसः? सम्यक् उत्तरम् अत्र किं भवति भवन्तः अपि वक्तुं शक्नुवन्ति एव। पञ्चरात्रं रूपकस्य प्रधानरसः किम् अस्ति? पञ्चरात्रं सम्यक् एव। पञ्चरात्रम् इति रूपकस्य यदि वयं पश्यामः चेत् पञ्चरात्रम् इति रूपकस्य प्रधानरसः यदि किमपि भवति तर्हि सः भवति एव वीररसः इति। हास्यरसः नास्ति, शृङ्गारः अपि नास्ति, रौद्रः अपि नास्ति, सम्यक् उत्तरं भवति वीररसः इति। परवर्ती प्रश्नं प्रति पश्यामः। पञ्चरात्रं विषये सामान्यरूपेण चर्चां कुर्मः एव। किं वदति पञ्चरात्रः इति विषये? अस्मिन् नाटके त्रयः अङ्काः सन्ति। वास्तविकरूपेण अत्र अङ्कानां संख्या का भवति? त्रयः एव। अत्र त्रयः अङ्काः एव सन्ति। यज्ञसमाप्तेः परं द्रोणाचार्यः दुर्योधनं दक्षिणरूपेण राज्यस्य अर्धभागम् एव याचनां करोति। किन्तु दुर्योधनः किं वदति? यदि पञ्चरात्र अभ्यन्तरे पाण्डवानां दर्शनं यदि भवति चेत् स दास्यति। सौभाग्यवशात् पाण्डवानां दर्शनं भवति, राज्यस्य अर्धभागमपि द्रोणाचार्यः प्राप्नोति एव। अतः एतद् आसीदेव पञ्चरात्रम् इति नाटकस्य एव सारमर्म इति वक्तुं शक्नुमः एव। अस्तु, परवर्ती प्रश्नः अस्ति। पञ्चरात्रं कस्य विधयः रचना अस्ति? पञ्चरात्रं कस्य विधयः रचना अस्ति? सम्यक् उत्तरम् अत्र किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। पञ्चरात्रं कस्य विधयः रचना अस्ति? अत्र सम्यक् विकल्पः किं भवति? समबकारस्य। पञ्चरात्रम् अस्माकं समबकारस्य एव एकः किं भवति? रचना एव भवति एव। परवर्ती प्रश्नः अस्ति पश्यन्तु। मध्यमव्यायोगस्य कथायाः आधारः अस्ति। मध्यमव्यायोगः इति यद् नाटकम् अस्ति तस्य किम् आधारः भवति? रामायणं, महाभारतं, गीता अथवा इतिहासः? मध्ये इत्युक्ते तु भवन्तः अवगन्तुम् अर्हन्ति। मध्यम इत्युक्ते मध्यमव्यायोगः इति कथायाः आधारे यदि कश्चन भवति तद्भवति एव महाभारतम् इति। महाभारतसन्दर्भात् एव किं भवति? मध्यम व्यायोगः इति कथा एव आगच्छति, अर्थात् तद् भीमस्य विषये वर्णनं भवति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। मध्यमव्यायोगविषये सामान्यरूपेण अत्र अस्ति अपि। एकाङ्कविशिष्ट एव एतद् नाटकं भवति अथवा रूपकः भवति। मध्यमपुत्र भीमेन घटोत्कचहस्तेन ब्राह्मणपुत्रस्य जीवनरक्षाविषये वर्णनं भवति। मध्यमपुत्रः भवति भीमः, तस्य पुत्रः घटोत्कच, तस्य हस्तेन एव ब्राह्मणपुत्रस्य रक्षा विषये एव अत्र मुख्यरूपेण वर्णनं भवति। परवर्ती प्रश्नः अस्ति। मध्यमव्यायोगः कस्य विधयः रचना? मध्यमव्यायोगः कस्य विधयः रचना अस्ति? नाटकम् अथवा व्यायोगः, अङ्कः अथवा कोऽपि नास्ति? अत्र सम्यक् उत्तरं किं भवति भवन्तः अपि वक्तुम् अर्हन्ति एव। मध्यमव्यायोगः कस्य विधयः रचना भवति इत्युक्ते अत्र सम्यक् उत्तरं भवति व्यायोगः इति। अत्र सम्यक् विकल्पः किं भवति? व्यायोगः इति। परवर्ती प्रश्नः अस्ति। निम्नलिखितेषु रामकथा आधारितं नाटकम् अस्ति। अधः यानि नाटकानि सन्ति तेषु नाटकेषु रामकथा आधारितं नाटकं किम् अस्ति? अभिषेकनाटकं, बालभारतं, स्वप्नवासवदत्तम् अथवा कर्णभारः इति। वक्तुं शक्नुमः एव। निम्नलिखितेषु रामकथा आधारितं नाटकं किम् अस्ति? अभिषेकनाटकं, बालभारतं, क्षम्यतां बालचरितम् इति भारतम् अभवत् एव, स्वप्नवासवदत्तम् अथवा कर्णभारः। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? प्रथमविकल्पः एव अभिषेकनाटकम्। अभिषेकनाटके एव किम् अस्ति? रामस्य विषये, अर्थात् रामस्य जन्मतः अभिषेकपर्यन्तं सम्पूर्णविषये तत्र वर्णनं भवति एव। बालचरितम् इति यत्र भवति चेत् श्रीकृष्णस्य विषये महाभारतसन्दर्भात् अस्ति। स्वप्नवासवदत्तं तु भिन्नं भवति, कर्णभारः अपि महाभारतसन्दर्भात् अस्ति। रामकथाधारितनाटकम् इत्युक्ते अभिषेकनाटकमेव सम्यक् भवति। पश्यन्तु, एतद्विषये सामान्यरूपेण षड् अङ्कात्मकम् एकं नाटकं भवति एतत्। पुनश्च अत्र किष्किन्धाकाण्डतः लङ्काकाण्डपर्यन्तं सम्पूर्णकथा संक्षेपेण वर्णनं भवति एव, अर्थात् रामस्य जन्मतः रावणस्य वधपर्यन्तम्। अन्ते रावणस्य वधात् परं रामस्य राज्याभिषेकविषये वर्णनं भवति, अर्थात् प्रारम्भिकसमये रामस्य जन्मतः आरभ्य पुनश्च रामस्य राज्याभिषेकपर्यन्तं सम्पूर्णरूपेण अत्र किं भवति? वर्णनं भवति एव। अस्तु, परवर्ती। अभिषेकनाटके प्रधानरसः अस्ति। अभिषेकनाटके यद्भवति तस्मिन् नाटके
प्रधानरसः किं भवति इति प्रश्नं करोति एव। शृङ्गारः, करुणः, हास्यः, वीरः। अत्र सम्यक् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अभिषेकनाटके कस्य रसस्य प्रधानरूपेण प्रयोगः भवति? पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? करुणरसः इति। परवर्ती प्रश्नं पश्यन्तु। प्रतिमानाटकं कस्य कृतिः अस्ति? प्रतिमानाटकम् एतद् कस्य कृतिः भवति? भासस्य, कालिदासस्य, भारवे, भर्तृहरेः। सम्यक् अस्ति एव। भासस्य, कालिदासस्य, भारवे, भर्तृहरेः। प्रतिमानाटकस्य रचनाकारी यदि कश्चन भवति चेत् सः भवति एव भासः इति। अतः सम्यक् विकल्पत्र किं भवति? भासस्य इति। प्रतिमानाटकः कस्य कृतिः इत्युक्ते भासस्य कृतिषु एव एतदागच्छति प्रतिमानाटकम् इति। प्रतिमानाटकमपि पुनश्च रामायणसन्दर्भीय एव भवति। 7 अङ्कात्मक एव नाटकं भवति। मुख्यरूपेण अत्र रामस्य जीवनी एव अत्र वर्णनं भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। भर्तृस्नेहात्साही दग्धापि दग्धा, दग्धापि अदग्धा इति का भवति? अत्र प्रश्नं करोति। भर्तृस्नेहात् सा हि दग्धा अपि अदग्धा, अर्थात् एतद् वाक्यं कस्य कृते अस्ति अथवा दग्धापि अदग्धा का आसीत्? अवन्तिका, वासवदत्ता, पद्मावती, अंगारवती। अत्र सम्यक् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति। भर्तृस्नेहा सा हि दग्धा अपि अदग्धा इति का भवति? वाक्यमेतत् कुतः अस्ति इति एतद् ज्ञातव्यं भवति। भर्तृस्नेहा सा हि दग्धा अपि अदग्धा इति वाक्यं मुख्यरूपेण आगच्छति अस्माकं स्वप्नवासवदत्तम् इति नाटकात् एव। प्रथमाङ्के एव एतद् वाक्यं भवति। वासवदत्ताम् आधारीकृत्य एव एतद् वाक्यं तत्र कथितं भवति। यतोहि वासवदत्ता तत्र किं भवति? भर्तृस्नेह नाम स्नेहकारणात् एव सः जीविता भूत्वा अपि मृतासदृशः एव अस्ति। अतः अत्र सम्यक् विकल्पः भवति वासवदत्ता इति। कदाचित् समयः भवति चेत् तद् भासस्य प्रसिद्धनाटकं स्वप्नवासवदत्तं विषये चर्चां कुर्मः एव स्वतन्त्ररूपेण, स्वतन्त्रसत्रे एव। तथापि एकवारं स्वप्नवासवदत्तं विषये जानीमः एव। 6 अङ्कानाम् एव नाटकं भवति। भासस्य प्रसिद्धं नाटकम् एतत् भवति। योगन्धनारायणं वासवदत्तयाः मृत्युप्रवादं प्रसार्य उदयनं पद्मावत्या समं विवाहं, पुनश्च उदयनस्य अपहृतस्य राज्यं पुनः प्राप्तिविषये अत्र वर्णनं भवति। योगन्धनारायण यः भवति तत्र मन्त्री एव, सः किं करोति? वासवदत्तायाः मृत्युप्रवादं विषयं तत्र सम्पूर्णदेशे एव प्रसारयति। अनन्तरम् उदयनं पद्मावत्या सह विवाहं कारयति। पुनश्च उदयनात् एव उदयनस्य अपहृतराज्यं पुनश्च प्राप्नोति एव। 5म अङ्के एव उदयनं किं करोति? वासवदत्तां स्वप्ने एव पश्यति। तेन कारणेन एव किं भवति? तस्य नाटकस्य नाम भवति स्वप्नवासवदत्तम् इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। कामदेवस्य बाणाः सन्ति 5, 6, 7, 8। कामदेवस्य बाणानां संख्या का इति अत्र प्रश्नं करोति एव। वदामि एव अत्र सम्यक् उत्तरं किं भवति? कामदेवस्य बाणाः कति इति। तस्मात् एव अस्ति एव स्वप्नवासवदत्तात् एव अत्र सम्यक् उत्तरं भवति 5 इति। कामदेवस्य बाणाः सन्ति 5 एव। कस्य रक्षणं दुःखपूर्णं भवति? धनस्य, वित्तस्य, न्यायस्य अथवा कोऽपि नास्ति? कस्य संरक्षणं रक्षणं दुःखपूर्णं भवति इति प्रश्नं करोति एव। धनस्य अथवा वित्तस्य अथवा न्यायस्य, क्षम्यतां न्यासस्य अथवा एतेषु किमपि नास्ति इति। अत्र वदामः एव सम्यक् उत्तरं किं भवति? कस्य रक्षणं बहु कष्टं भवति इति, रक्षणं दुःखदायकं भवति इति। अत्र सम्यक् उत्तरं किं भवति? न्यासस्य इति। कस्य रक्षणं दुःखपूर्णं भवति इत्युक्ते न्यासस्य रक्षणमेव दुःखपूर्णं भवति एव। परवर्ती प्रश्नं पश्यामः। प्रद्वेषो बहुमानता कस्मात् उपजायते? संकल्पात्, कारणात्, व्यासात्, भावात्। अत्र वाक्यं वदति प्रद्वेषः बहुमानो, प्रद्वेषो बहुमानो ता कस्मात् उपजायते। एतद् वाक्यं कस्मात् उपजायते इति प्रश्नं करोति एव। क्षम्यतां, 4 विकल्पाः सन्ति। संकल्पात्, कारणात्, व्यासात् अथवा भावात् इति एवं प्रकारेण 4 विकल्पाः सन्ति। प्रद्वेषः बहुमानः संकल्पात् उपजायते। प्रद्वेषः बहुमानोता संकल्पात् उपजायते, अर्थात् तत्र सम्यक् उत्तरं भवति संकल्पात् इति। परवर्ती प्रश्नः अस्ति। स्वप्नवासवदत्तं नाटकस्य विदूषकस्य नाम किम् अस्ति?
कश्चन बहु महत्त्वपूर्णप्रश्नः इति भवन्तः चिन्तयितुम् अर्हन्ति एव। स्वप्नवासवदत्तं नाटकस्य विदूषकस्य नाम किम् अस्ति? तत्र मात्स्यः, भासः, वसन्तकः, विदूषकः। सम्यक् विकल्पः अत्र किं भवति भवन्तः वक्तुम् अत्र शक्नुवन्ति एव। अत्र सम्यक् विकल्पः किं भवति? स्वप्नवासवदत्तस्य नाटकस्य यः विदूषकः अस्ति तस्य नाम भवति वसन्तकः इति। एतत् स्मरणे स्थापयामः। वसन्तकः भवति यथा स्वप्नवासवदत्तं भासस्य प्रसिद्धं नाटकम् अस्ति, तद्वदेव कालिदासस्य यत् प्रसिद्धं नाटकं भवति अभिज्ञानशाकुन्तलं, तस्य नाटकस्य कः विदूषकः अस्ति, विदूषकस्य नाम किम् अस्ति, तद् वयम् इदानीं वक्तुं शक्नुमः एव। तद् चाट् बाक्स् मध्ये वदन्तु अभिज्ञानशाकुन्तलम् इति नाटकस्य विदूषकस्य नाम किम् अस्ति इति। सम्यक् एव, अस्तु। तावत्पर्यन्तं वयं परवर्ती प्रश्नं प्रति गच्छामः। स्वप्नवासवदत्तं नाटके स्वप्नदृश्यं कस्मिन् अङ्के भवति? पञ्चमे अथवा षष्ठाङ्के अथवा तृतीय अंके अथवा चतुर्थे? उदयनस्य किं भवति? तत्र स्वप्ने आगच्छति एव। वासवदत्तां स स्वप्ने पश्यति। स स्वप्नविषये कुत्र वर्णितम् अस्ति इति स प्रश्नं करोति एव। स्वप्नवासवदत्तं नाटके स्वप्नदृश्यं कस्मिन् अङ्के वर्णनम् अस्ति इति स प्रश्नं करोति एव। पञ्चमे, षष्ठे अथवा तृतीये अथवा चतुर्थे, एवं प्रकारेण चत्वारविकल्पाः सन्ति एव। भवन्तः वक्तुं शक्नुवन्ति अत्र किं सम्यक् उत्तरं भवितुम् अर्हति। स्वप्नवासवदत्त नाटके स्वप्नदृश्यं कस्मिन् अङ्के वर्णनं भवति? सम्यक्, सर्वेषाम् उत्तरं सम्यक् अस्ति एव। पञ्चमे इति एव शुद्धं भवति। हा, अस्तु। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति, कः अनतिक्रमणीयः भवति? नियमः, विधिः अथवा कानून् अथवा व्रतः? अतः कः अनतिक्रमणीयः भवति? विधिः एव अस्माकं किं भवति? अनतिक्रमणः भवति एव। समानमेव स्वप्नवासवदत्तात् एव सङ्गृहीतः भवति। भाग्यपङ्क्तिः कथं गच्छति? अत्र वक्तुं शक्नुमः भाग्यपङ्क्तिः कथं गच्छति इति। चक्रारपङ्क्तिरिव पङ्क्तिरिव चक्र इव कोऽपि नास्ति। अत्र सम्यक् विकल्पः किं भवितुमर्हति? भवन्तः वक्तुं शक्नुवन्ति भाग्यपङ्क्तिः कथं गच्छति, भाग्यपङ्क्तेः गमनं कथं भवति? अत्र सम्यक् विकल्पः किं भवति? चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः। चक्रवत् एव भाग्यपङ्क्तिः अस्माकं गच्छति एव। अतः सम्यक् विकल्पः अत्र किं भवति? भाग्यपङ्क्तिः कथं गच्छति इत्युक्ते चक्रवत् एव गच्छति एव। परवर्ती प्रश्नः अस्ति, नाटके नेपथ्य इति शब्दस्य अर्थः भवति? नाटकं तु वयं जानीमः, नाटके नेपथ्य इति शब्दस्य को अर्थः भवति? आकाशः, रङ्गमञ्चः, पर्दा अथवा पर्दयः पृष्ठतः? जानीमः एव। अत्र सम्यक् विकल्पः किं भवति? पर्दयः पृष्ठतः। पर्दयः यत् अस्माकं पर्दा भवति तस्य पृष्ठभागात् एव तदेव किम् उच्यते? नेपथ्य इति। यस्मिन् स्थाने किमपि न वक्तव्यं भवति तस्मिन् स्थाने एव किं भवति? नेपथ्य एव वदति एव। अर्थात् किमपि अश्वानां शब्दं भवति अथवा राजा क्षिप्रगत्या गच्छति तस्मिन् स्थाने किं भवति? पर्दा यत् भवति, स्क्रीन् भवति, तस्य पृष्ठतः एव कश्चन स्थित्वा एव वदति। इदानीं राजा बहु क्षिप्रवेगेन गच्छन्ति अथवा राक्षसैः सह तस्य युद्धं भवति इत्यादि सर्वं कस्य कार्यं भवति? तदेव नेपथ्ये एव कार्यं भवति एव। अस्तु, परवर्ती प्रश्नं पश्यन्तु। स्त्री स्वभावस्तु कातरः कस्य कथनम् अस्ति? स्त्री किं वदति? स्वभावस्तु कातरः इति कस्य कथनम् अस्ति? उदयनस्य अथवा विदूषकस्य अथवा योगन्धनारायणस्य अथवा दर्शकस्य? स्त्री, अत्र प्रश्नं करोति, पुनश्च एकवारं वदामि। स्त्री स्वभावस्तु कातरः एतद् वाक्यं कस्य अस्ति इति प्रश्नं करोति। तर्हि अत्र सम्यक् उत्तरं किं भवति? उदयनस्य। उदयनस्य एतद् वाक्यं भवति स्त्री स्वभावस्तु कातरः इति। परवर्ती प्रश्नः अस्ति, उदयन वेन्दुः सर्वाण वासवदत्त बलो बलस्य त्वां पद्मावतीने पूर्णो वसन्तकरमो भुञ्जो पाताम्। उपयुक्तश्लोके अलङ्कारः अस्ति। वास्तविकरूपेण अस्माकम् अलङ्कारः इति भागः एव नास्ति, तथापि अत्र प्रश्नः आगतं, तस्मात् कारणात् अत्र सामान्यरूपेण वदामः एव। अत्र किं सम्यक् उत्तरं भवितुम् अर्हति? सम्यक् एव श्लेषालङ्कारः भवति एव। वासवदत्तायाः प्रियविनयः नाम किम् अस्ति? या वासवदत्ता अस्ति, वासवदत्तायाः प्रियविनयः नाम किम् अस्ति?
स्वरमती, गुणमती, गुणवती, घोषवती अथवा त्रैत्रिमुखी। अत्र सम्यक् विकल्पः किं भवितुमर्हति भवन्तः वदन्तु। वासवदत्तया प्रियविनयः नाम यदि किमपि भवति तदुच्यते एव घोषवती इति। घोषवती एव वासवदत्तया प्रियविना एव भवति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। स्वप्नवासवदत्ते नाटके अङ्काः सन्ति। स्वप्नवासवदत्तं तु भवन्तः नाटकं जानन्ति। स्वप्नवासवदत्त नाटके अङ्कानां संख्या का अस्ति? अत्र वदति 5, 6, 7 अथवा 8। किं सम्यक् उत्तरं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। स्वप्नवासवदत्ते अङ्कानां संख्या अस्ति, सम्यक् अस्ति एव, 5 एव अङ्काः सन्ति तत्र। अतः सम्यक् विकल्पः अत्र किं भवति? 5 अङ्काः सन्ति इति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः एव। सम्यक्। काव्यविधयः दृष्ट्या स्वप्नवासवदत्तम् एकं किम् अस्ति? महाकाव्यं, खण्डकाव्यं, नाटकम् अथवा कथा। यदस्माकं काव्यं भवति, एकं भवति दृश्यकाव्यम्, अपरम् एकं भवति श्रव्यकाव्यम् इति। दृश्यकाव्ये किं भवति? नाटकम् आगच्छति, किन्तु श्रव्यकाव्ये गद्यं पद्यम् एते सर्वे गच्छन्ति। अतः काव्यविधा दृष्ट्या अस्माकं यत् स्वप्नवासवदत्तम् अस्ति तदेकं किम् अस्ति? वदामः एव अत्र किं भवति सम्यक् उत्तरं। एकवारं सर्वे वदामः, तेन अपि ज्ञायते एव किं भवति, कति जनानां बोधनं भवति। सम्यक् एव अत्र काव्यविधा दृष्ट्या एव किं भवति, स्वप्नवासवदत्तम् एकं किं भवति, अस्माकं नाटकमेव भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अत्र वदति, एतेषु किं भासस्य नाटकं नास्ति? क्षम्यतां, एतेषु किं भासस्य नाटकं नास्ति? अत्र अन्तिमपृष्ठे भ्रमवशात् एव आगतम् अस्ति। किम् एतेषु भासस्य नाटकं नास्ति? प्रतिमानाटकं, मध्यमव्यायोगः, अभिमारकं, मालविकाग्निमित्रं। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? एतेषु एव मालविकाग्निमित्रं यद् भवति तदेव भासस्य कृति नास्ति। मालविकाग्निमित्रं कस्य कृति अस्ति तद् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। अन्ये ये यः त्रयः तिस्रः कृतयः सन्ति, यथा प्रतिमानाटकं, मध्यमव्यायोगः, अभिमारकम्, एते सर्वे एव, एताः सर्वाः एव किं भवति, भासस्य एव कृति भवति। किन्तु मालविकाग्निमित्रम् इति कस्य कृति अस्ति तद् भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। परवर्ती प्रश्नः अस्ति, एतेषु किं न भासस्य नाटकं? कर्णभारम्, उरुभङ्गः, मूर्च्छकटिकं, चारुदत्तम्। अत्र तथैव अत्रापि समानरूपेण एतेषु किं न भासस्य नाटकम् इत्युक्ते अत्र मूर्च्छकटिकमेव भवति, भासस्य नाटकं न भवति। अन्यं सर्वं यथा कर्णभारः भवतु, उरुभङ्गः भवतु अथवा चारुदत्तं भवतु, ते सर्वे भासस्य नाटकानि एव भवन्ति। मूर्च्छकटिकस्य रचनाकारः कः तद् भवन्तः कामेण्ट् बाक्स् मध्ये एव वदन्तु एव। परवर्ती प्रश्नः अस्ति, अभिमारकनाटकं कस्य कथावस्तुना आधारितम् अस्ति? अभिमारकं यत् नाटकम् अस्ति तद् कस्य कथा आधारितं भवति? महाभारतकथा, रामायणकथा, वैदिककथा अथवा काल्पनिककथा। यत् अभिमारकम् इति एकं नाटकम् अस्ति, यथा चारुदत्तम् एकम्, अपरम् एकमस्ति अभिमारकम् इति। तद् पृच्छति, अत्र अभिमारकम् इति यद् नाटकं भवति तद् अभिमारकम् इति नाटकं कस्य कथावस्तुना आधारितम् एव भवति? तद् वदामः एव, तद् महाभारतकथा आधारितम् अथवा रामायणकथा अथवा वैदिककथा अथवा काल्पनिककथा। अत्र किं सम्यक् उत्तरं भवति भवन्तः अत्र वक्तुं शक्नुवन्ति एव। सम्यक् एव, अत्र अभिमारकम् इति यद् नाटकमस्ति तत् काल्पनिककथा आधारितम् अस्ति। एकं चारुदत्तम्, अपरमेकम् अभिमारकम्। एते कथाद्वयम् अथवा एते कथे एव काल्पनिका एव भवति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। दूतवाक्यनाटकं केन विरचितं? दूतवाक्यनाटकं केन विरचितं? महाकवि व्यास, महाकवि कालिदास, महाकवि विशाखदत्त अथवा महाकवि भास। अत्र सम्यक् उत्तरं किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। दूतवाक्यनाटकं केन विरचितम् इति सम्यक् एव, महाकवि भासद्वारा एव दूतनाटकानाम् एव आरम्भः भवति। तद् दूतकाव्यं भवतु अथवा दूतघटोत्कचं भवतु, एते सर्वे एव किं भवति, महाकवि भासस्य एव कृतिषु एव आगच्छति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। स्वप्नवासवदत्तनाटके कः नायकः? स्वप्नवासवदत्तं यद् नाटकमस्ति तत्र नायकः कः भवति? योगन्धनारायण, राजा प्रद्यूतः, महाराजा उदयनः अथवा महाराजः कामान्धः। सम्यक् उत्तरम् अत्र किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। स्वप्नवासवदत्तनाटके कः नायकः इति।
सम्यक् अस्ति एव। स्वप्नवासवदत्तं नाटकीं यदि भवन्तः पठितवन्तः तत्र नायकः भवति एव राजा उदयनः एव। उदयनः तत्र नायकः भवति, पुनश्च वासवदत्ता एव तत्र किं भवति, नायिका भवति। तस्य एका इतोपि पत्नी भवति, तस्याः नाम किम् अस्ति भवन्तः तत् कामेण्ट् बाक्स् मध्ये अवश्यं वदन्तु एव। परवर्ती प्रश्नं पश्यामः। पञ्चरात्रं नाटकं कस्य कथया आधारितम् अस्ति? पञ्चरात्रं यद् नाटकम् अस्ति तद् नाटकं कस्याः कथायाः आधारितं भवति? रामायणसन्दर्भात् अस्ति अथवा महाभारतसन्दर्भात्, काल्पनिकसन्दर्भात् अथवा वैदिकसन्दर्भात्? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? यद् पञ्चरात्रम् इति नाटकं भवति तद् नाटकं महाभारतकथाधारितं भवति। पूर्वमपि एतस्मिन् विषये चर्चां कृतवान् एव। परवर्ती प्रश्नः अस्ति, अत्यन्तः सरलः प्रश्नः अस्ति। महाकविभासस्य नाटकेषु किं सर्वश्रेष्ठम् इति कथ्यते? महाकविभासस्य यानि त्रयोदशानि नाटकानि सन्ति, तेषु त्रयोदशनाटकेषु प्रसिद्धं नाटकं किम् अस्ति इति प्रश्नं करोति। चारुदत्तं, मध्यमव्यायोगं, स्वप्नवासवदत्तम् अथवा प्रतिज्ञयोगन्धनारायणं? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? स्वप्नवासवदत्तम् इति। स्वप्नवासवदत्तमेव किं भवति? भासस्य त्रयोदशनाटकेषु प्रसिद्धं नाटकं भवति। परवर्ती प्रश्नः अस्ति, महाकविभासस्य किं नाटकं श्रीकृष्णस्य बाल्यलीला आधारितम् अस्ति? दूतवाक्यं, कर्णभारं, चारुदत्तम् अथवा बालचरितं? श्रीकृष्णस्य बालचरितसम्पर्कीय कथा इत्युक्ते बालचरितमेव भवति। परवर्ती प्रश्नः अस्ति, अभिषेकनाटकस्य कथावस्तु कस्याः कथायाः आधारितम्? अभिषेकनाटकं पुनश्च प्रतिमानाटकम्। एतद् नाटकद्वयम् एव किं भवति? रामायणकथातः एव संश्लिष्टः भवति। रामायणकथाभिः सह एव एतद् नाटकं किं भवति? कथया सह एव सम्पर्कितः भवत्येव। अतः सम्यक् विकल्पः अत्र भवति रामायणः इति। परवर्ती प्रश्नः अस्ति, अभिषेकनाटकं केन विरचितम्? अभिषेकनाटकं केन विरचितम्? महाकविभासः, महाकविकालिदासः, महाकविभवभूतिः अथवा महाकविविशाखदत्तः? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? अभिषेकनाटकस्य रचनाकारः महाकविभासः इति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः किम् अस्ति पश्यामः। क्षम्यतां, महाकविभासस्य किं नाटकं रामायणकथावस्तु आधारितम् अस्ति? महाकविभासस्य किं नाटकं रामायणकथावस्तु आधारितमेव भवति एव। मध्यमव्यायोगं, स्वप्नवासवदत्तं, प्रतिमानाटकम् अथवा पञ्चरात्रं? महाकविभासस्य किं नाटकं रामायणकथावस्तु आधारितं? मया पूर्वमेव उक्तमेव, अभिषेकनाटकम् अपरमेकं भवति प्रतिमानाटकम्। अतः सम्यक् उत्तरम् अत्र किं भवति? प्रतिमानाटकम् इति। पञ्चरात्रं नाटकं केन विरचितम्? एकं नाटकम् अस्ति पञ्चरात्रम् इति। तत् पञ्चरात्रं नाटकं केन विरचितं? महाकविकालिदासः, महाकविभासः, विशाखदत्तः, भवभूतिः? अधिकं चर्चां न कुर्मः एव। पञ्चरात्रं नाटकस्य रचनाकारः भवति महाकविभासः इति। महाभारतसन्दर्भात् एव अस्ति एव। महाकविभासस्य स्वप्नवासवदत्तं नाटकसम्बन्धितनाटकं किं? मध्यमव्यायोगं, प्रतिमानाटकम्, अभिषेकनाटकम् अथवा प्रतिज्ञयोगन्धनारायणं? प्रतिज्ञयोगन्धनारायणं। स्वप्नवासदत्तं नाटकं केन सह सम्बन्धितः भवति इत्युक्ते प्रतिज्ञयोगन्धनारायण इति नाटकेन सह सम्बन्धितः भवति एव। परवर्ती प्रश्नः अस्ति, प्रतिज्ञयोगन्धनारायणनाटकं कस्य कथावस्तुना आधारितम् अस्ति? महाभारतं कथावस्तु, रामायण, काल्पनिक अथवा वैदिककथावस्तु? प्रतिज्ञयोगन्धनारायण यद् नाटकम् अस्ति तद् नाटकं नाम केन विषयेन सह एव सम्बन्धितः भवति इति प्रश्नं करोति एव। एकवारं पुनश्च अवगच्छन्तु। अत्र प्रश्नं किं करोति? प्रतिज्ञयोगन्धनारायणनाटकं कस्य कथावस्तुना आधारितम् अस्ति इति। अत्र पश्यामः चेत् अत्र किं भवति? अत्र सम्यक् उत्तरं भवति काल्पनिकम् इति। काल्पनिककथावस्तु आधारितमेव भवति प्रतिज्ञयोगन्धनारायणनाटकमेव। तद् पश्यामः अन्तिमं प्रश्नमिति चिन्तयन्तु। प्रतिज्ञयोगन्धनारायणनाटकं केन विरचितम्? अत्यन्तं सरलः भवति एव। महाकविभासद्वारा विरचितं भवति प्रतिज्ञयोगन्धनारायणं। प्रोफेसर् गवेषक टी गणपतिशास्त्री महोदय मतानुसारेण महाकविभासः कति नाटकानां रचयिता? सम्यक् उत्तरम् अत्र 13। मन्ये प्रायः 10 अथवा 12 अधिक 90 अथवा 10 एव तत्र गवेषक टी गणपतिशास्त्री महोदय वदति एव। कः महाकविभासस्य समयः? परवर्ती प्रश्न तस्य जन्म सम्पर्के वदति। महाकविभासस्य जन्म किम् अस्ति इति।
अत्र पश्यामः चेत् ख्रीष्टपूर्वचतुर्थशताब्दी भवति तस्य जन्म। महाकवि दण्डी कस्यां कथायां महाकवि स्मरणम् अकरोत्? अवन्तिसुन्दरी कथा, दण्डिनः एव कृतित्रयं भवति, तेषु एव सः किं करोति, दशकुमारचरितम् एकं भवति, पुनश्च अवन्तिसुन्दरी कथा इति एकम् अस्ति, अन्यमेकं किमस्ति तद् भवन्तः एव कामेण्ट् बाक्स् मध्ये वदन्तु एव। महाकवि कालिदासस्य कस्मिन् नाटके महाकविभासस्य विषये उल्लेखः अस्ति? कुमारसम्भवे, अभिज्ञानशाकुन्तले, अथवा मालविकाग्निमित्रे अथवा मेघदूते। सम्यक्, मालविकाग्निमित्रे एव तद् कालिदासः भासस्य विषये वर्णनं करोति। अन्तिमप्रश्नः अस्ति, संस्कृतसाहित्ये कः प्राचीनतमः नाट्यकारः? अत्यन्तसरलः प्रश्नः एव अस्ति, तत्र सम्यक् उत्तरं किं भवति? भासः इति। मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयं प्रायः 50 प्रश्नानां विषये चर्चां कृतवन्तः एव। पुनश्च अग्रिमसत्रे इतोपि प्रश्नान् चर्चयामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः, शुभरात्रिः।